वर्णानाम् अनित्यत्वे वर्णसमूहरूपस्य पदस्यापि अनित्यत्वं पदसमूहरूपस्य वाक्यस्यापि अनित्यत्वं तथा च वाक्यात्मकः वेदः अपि अनित्यः इति सिद्धम्। तदा किञ्चित् पुनः पृच्छति मीमांसकः, अत्र ध्वंसप्रतियोगित्वं प्रागभावप्रतियोगित्वरूपम् अनित्यत्वं स्वीक्रियते, परन्तु प्रवाह अविच्छेदः यः अस्ति तथाविधं नित्यत्वं तु अस्माभिः स्वीक्रियते वेदस्य इति अत्र पूर्वपक्षः आरभ्यते। तदा नैयायिकैः समाधानं दत्तं। पूर्वमेव द्वितीयस्तबकारम्भे सर्गप्रलयसम्भवात् इति उक्तं। सर्गः प्रलयः अस्ति इत्यतः सः प्रवाह अविच्छेदरूपं यत् नित्यत्वं यदस्ति तत् न उपपद्यते इति अत्र खण्डनं। तदा पृच्छति, प्रलयः इति कश्चन पदार्थः प्रलयबाधकानि अनुमानानि सन्ति इति अत्र आरभ्यते। इदानीं प्रकृते वेदस्य न भवति, न अस्माभिः सर्गप्रलय इति स्वीक्रियते, कस्यापि न भवति, कस्यापि न भवति। तत्रापि उच्यते वृत्तिरोधः सुषुप्तिवत् इत्यनेन उच्यते। वृत्तिर्नाम यद् अदृष्टं यदस्ति तस्यापि प्रतिरोधः स्वीक्रियते अस्माभिः। सर्गप्रलयसम्भवास्तावत् नैयायिकमते अत्यन्तम् अनुकूलः, न कदाचित् अनीदृशं जगत् इति वदतां पक्षं खण्डयितुमेव इदम् उच्यते। तथा सति नित्यं किमपि शब्दस्य नित्यत्वं न भविष्यति, वर्णनित्यत्वं न भवति, शब्दस्य नित्यत्वं न। शब्दस्य ध्वंसप्रतियोगित्वरूपं ध्वंस अप्रतियोगित्वरूपं नित्यत्वमपि न भवति। एतादृशं यत् पारिभाषिकम् अविच्छिन्नत्वं यदस्ति तदपि न भवति इत्येव अत्र प्रतिपाद्यते। पारिभाषिक अविच्छिन्नत्वं नाम अविच्छेदरूपं नित्यत्वं भवतु इति प्रश्नः क्रियते। तदा अस्माभिः प्रलयः इति किञ्चिदस्ति इति कृत्वा प्रलयकाले तद् शब्दस्य विच्छेदः भवति इति कृत्वा अविच्छेदरूपं नित्यत्वमपि नोपपद्यते। एवं तदन्यत् प्रत्येकं क्षणे कश्चन वेदम् उच्चारयत्येव। इदानीं स्थितिकाले सृष्टिकालम् आरभ्य लयकाले तु कश्चन उच्चारयति, तथा नास्ति। कालस्य नास्ति, कालसमूहस्य स्वीकारे घण्टात्मके वा दिनात्मके वा काले एतत् जातीयः कश्चन एवं सत्यं भेदः अस्ति, भेदः अस्ति एव। पूर्वोक्तरीत्या घटादे प्रवाहतः नादित्वं भवति, वेदस्य तु विच्छिन्नत्वम् अस्ति इति भेदः भवति। तत्तु सः प्रवाहः अपि अनित्यः इत्येव सिद्धान्तसम्मतः। प्रवाहः किं सत्यं भो, प्रवाहः नाम प्रवाहः न, प्रवाह अनित्यत्वम् इति शब्दस्य कोऽर्थः? उत्पन्नत्वे सति स्वसजातीय व्यक्त्यन्तरस्य पूर्वकाले सत्वम्। एवं स्वप्रागभाव व्यापक स्वसजातीयकत्वम्। एवं तत्र इदानीं कश्चन पदार्थः स्वसजातीयपदार्थान्तरं पूर्वमासीत्, स्वप्रागभाव व्यापक स्वसजातीय पदार्थ। तदपि सृष्टेः परं प्रलयात् पूर्वं यदस्ति तत्र उपपाद्यते। सत्यं भो, भवदुक्तं सर्वेषां मुक्ति एकैव वर्तते अत्र। तथा च अत्र प्रलयबाधकानि अनुमानानि अत्र उपपाद्यन्ते।
तैः उच्यते अहोरात्रं किञ्चित् अहोरात्रपूर्वकम् अहोरात्रत्वात् अद्यतन अहोरात्रवत् इति अनुमानं प्रथमम् अनुमानम्। अनेन किं प्रतिपादितम् इत्युक्तौ प्रलयः इति कश्चन पदार्थः नास्ति एव। अतः यद् अहोरात्रं दृश्यमानमस्ति तत्सर्वमपि किञ्चित् अहोरात्रपूर्वकमेव भवति इति कृत्वा मध्ये विच्छेदः एव नास्ति इति कृत्वा प्रलयः नैव सिद्ध्यति इति अनुमानेन प्रतिपादितं। दृष्टान्तः कः? अद्यतन अहोरात्रं यदस्ति तद्दृष्टान्तः। अत्र एकैकम् अनुमानम् उक्त्वा उपपाद्य अग्रे गमिष्यामि। तत्र अनुमाने यः विचारः अस्ति तदेव अत्र उपपाद्यते। अस्मिन् अनुमाने दूषणमस्ति वर्षादिवत् भवोपाधिः इति। अत्र अस्मिन् अनुमाने भवः एव उपाधिः इति उच्यते। तत्र दृष्टान्तः उच्यते वर्षादिनं वर्षादिनपूर्वकं वर्षादिनत्वात् अद्यतनवर्षादिनं दृष्टान्तः तत्र तद् उच्यते सर्वं क्रमेण प्रतिपाद्यते। तदेव उपाधिः उच्यते। उपाधिः उच्यते। तत्र भवोपाधि भवः नाम ब्रह्माण्डस्थितिः ब्रह्माण्डस्थितिः भवः इति उच्यते। अत्र उपाधिः वर्षादिनं वर्षादिनपूर्वकं वर्षादिनत्वात् अद्यतनवर्षादिनवत् इति अस्मिन् अनुमाने उपाधिदोषः आशङ्कितः। सिंह कन्या राशि संसर्गः तथाविध संसर्गः एव अत्र उपाधिः इति उच्यते। अत्र कथमिति प्रतिपाद्यते। साध्यव्यापकत्वे सति अव्यापकत्वम् उपाधिः साध्यव्यापकत्वे सति साधन अव्यापकत्वम् उपाधित्वं तत् यथा श्रुतम् इदानीम् आपाततः प्रतिपाद्य तत्र आशंका अपि क्रियते। कथम् उपाधित्वं कथम् उपपद्यते इति चिन्त्यते। अत्र इदानीं साध्यमस्ति वर्षादिनपूर्वकत्वं यत्र यत्र इत्युक्तौ अद्यतनवर्षादिने तत्र तावत् सिंहकन्या अन्यतर राशिसंसर्गः वर्तते इति कृत्वा सः साध्यव्यापकः सञ्जातः। अन्यतर नास्ति। सिंह कन्या राशि संसर्गः किं सिंह कन्या राशि संसर्गः राश्यो कालः सूर्यस्य रवेः अन्यतर इति न उक्तते। सूर्यस्य तावत् तत्र राशिप्रवेशः भवति किल। सिंहराशिं त्यक्त्वा कन्याराशौ प्रविशति। साधनमस्ति वर्षादिनत्वं तद् यत्र अस्ति इत्युक्तौ प्रथमवर्षादिने तत्र तावत् उपाधिर्नास्ति इति साधन अव्यापकः जातः इति उपाधिः इति अत्र उच्यते। इदानीं काचित् आशंका भवति। अत्र साध्यव्यापकत्वं कथं लभ्यते? नैव लब्धं। कुतः इत्युक्तौ वर्षादिनपूर्वकत्वं शरदृतौ प्रथमदिनेपि अस्ति। तत्र तावत् साधनं इदम् उपाधिः सिंहकन्या राशि संसर्गः यः अस्ति सः नास्त्येव इति कृत्वा साध्यव्यापकं न जातं। साधन वर्षादिनत्वं तत्र अस्ति। न साध्यं वर्षादिनपूर्वकत्वं तद् शरदृतौ आदिमदिने प्रथमदिने वर्षादिनपूर्वकत्वम् अस्ति परन्तु तत्र राश्यो संसर्गः नास्ति इति कृत्वा उपाधित्वं कथम् इति एकः। पुनः साधन अव्यापकम् इति उक्तम्। राश्यो संसर्गः इत्येव रवेः संसर्गः अन्यतर इति वर्तते व्याख्याने। राश्योः नाम इदानीं किं भवति? मूले तावत्
मूले तावत् राशिविशेषसंसर्गः इत्येव अस्ति। राशिविशेषसंसर्गः व्याख्याने तावत् अन्यतर राशि संसर्गः इत्यपि अस्ति व्याख्याने। न भवति, एक एव संसर्गः भवति, परन्तु एवं भवति वा उभयावच्छेदेन रवे संसर्गः उभयावच्छेदेन पश्यन्तु न तथा नास्ति। रवेः तथा ज्योतिषम् अहं न जानामि। रवेः सिंहराशिसंसर्गः अन्यत्र संसर्गः इत्युक्तौ सिंहराशिसंसर्गस्तु सिंहमासे पूर्णे सिंहमासे अस्ति। अत्र कन्याराशिसंसर्गः अनन्तरमासे सर्वत्र अस्ति। अस्माकं विवक्षितः कालः कः? यत्रापि वर्षा ऋतुः इति प्रयुज्यते एवं मासद्वयस्य तर्हि अन्यतर इति वक्तव्यं। समीचीनं, भवदुक्तं समीचीनं। साधनं अन्यतर इत्युक्ते दृढतया उच्यतां तत्र तु एतावान् विचारः किमर्थम्? उक्तमेव मया। भवती प्रकम्पनं क्रियते। प्रकम्पनं कृते त्यक्तवान्। शरत् प्रथमदिवसस्य कास्ति शरदरे वदतु वदतु। साधन अव्यापकः उपाधिः इति यदुक्तं पूर्वं तदपि न भवति। कुतः वर्षादिनत्वं तावत् प्रथमवर्षादिनेपि अस्ति। तत्र तावत् वर्षादिन उपाधिः सिंह कन्या अन्यतर राशि संसर्गस्तु नास्ति इति कृत्वा एकं क्षणं साधनं वर्षादिनत्वं यत्र यत्र इत्युक्तौ प्रथम वर्षादिनेपि अस्ति तत्र वर्षादिनपूर्वकत्वं नास्ति किल? उच्यते वर्षादिनत्वं तावत् इदानीं द्वितीयवर्षादिने वर्तते। तत्र तावत् उपाधिस्तु वर्तते इति कृत्वा साधनं व्यापकमेव जातम् इति कृत्वा आपाततः उपाधि इदम् अस्य उपाधित्वं कथम् इति प्रश्नः तदा उच्यते। विशिष्य अत्र अस्माभिः किम् उच्यते, इदानीं सः विचारः एव सञ्जातः। साधनव्यापकस्यापि अस्माभिः उपाधित्वं स्वीक्रियते। साधनं व्यापकस्यापि अस्माभिः उपाधित्वं स्वीक्रियते इति समाधाय किं यथा तत्र वर्षादिनं किञ्चित् वर्षादिनपूर्वकं वर्षादिनत्वादित्यत्र यथा अयं सोपाधिकः हेतुः तथैव अत्रापि अहोरात्रं किञ्चित् अहोरात्रपूर्वकम् अहोरात्रत्वादित्यत्रापि भवः नाम अत्र ब्रह्माण्डसंस्थितिः यः कालः वर्तते सः उपाधिः भवति इति अत्र प्रथम अनुमाने। अत्र पक्षः कः अस्ति? अहोरात्रं वर्षादिनं साधनव्यापकस्यापि उपाधित्वं स्वीक्रियते चेत् लक्षणं किं भविष्यति तस्मिन् मते? लक्षणम् अन्यथा भवेत् किल? कथं भवति? लक्षणं नाम यथा साध्यव्यापकत्वे सति साधन अव्यापकः उपाधिर्भवति। मुक्तावल्यां क्वचित् साधनव्यापकोऽपि उपाधिः इति मुक्तावल्यामपि प्रतिपादनं करका पृथ्वी कठिनत्वात् कठिनसंयोगवत्वात् कठिनत्वात् कठिनसंयोगवत्वात् वा अनुष्णानशीतस्पर्शवत्वं तत्र तत् लक्षणं किञ्चित् किं पक्षावृत्तित्वे सति स्मृतित्वम् इति केचित् इति मुक्तावली तदेव पृष्टम्। यत्र हेतुपन्यासे कृते सति अनुकूलस्तत्त्वो न लभ्यते तत्र साधन व्यापकोऽपि उपाधिः भवितुम् अर्हति इति फलितांशः। अत्र तु अप्रयोजकत्वशङ्कायाम् उत्तरं न लभ्यते खलु अनुकूलस्तत्त्वो न भवितुं शक्यते तस्मात् उपाधिः भवितुम् अर्हति। हेतुः अप्रयोजकः इत्येव उच्यते अत्रापि। तत्रैव खलु उपाधेः पर्यवसानं भवति। अत्र पक्ष आवृत्तित्वं कथं भवति अत्र वा वर्षादिने
पक्षावृत्तित्वं पक्षावृत्तित्वे सति इति परन्तु अत्र न उपपद्यते एव नोपद्यते खलु अपि च अत्र वर्षादिवत् भवोपाधिः इत्यत्र उपाधिव्यवहारः एवम् उच्यते एवं प्रतिपाद्यते यथा आद्रेन्द्रसंयोगे विद्यते धूमव्याप्यत्वम् आद्रेन्द्रसंयोगे धूमव्याप्यत्वं विद्यते तत् धूमव्याप्यत्वं यथा वह्नौ आरोप्यते धूमवान् वह्नेः इत्यत्र सः हेतुः सोपाधिकः इति यथा तत्र व्यवहारः क्रियते तथैव अत्रापि उपाधिनिष्ठं यत् साध्यव्याप्यत्वं नाम उपाधौ सिंहकन्या अन्यतरराशिविशेष सिंहकन्या अन्यतरराशिसंसर्गः यः उपाधिः तादृश उपाधौ विद्यमानं यत् वर्षादिनपूर्वकत्वं व्याप्यत्वम् अस्ति तद्व्याप्यत्वं हेतौ वर्षादिनत्वे अस्माभिः आरोप्यते इति कृत्वा अयं हेतुः सोपाधिकः इति एवम् अत्र व्याख्याने किम् उक्तमस्ति लक्षणं तु नोक्तमस्ति साध्यव्याप्यत्वम् अन्यत्र विद्यमानं यथा वा आरोप्यते उपाधिरित्युच्यते अन्यत्र विद्यमानस्य साध्यव्याप्यत्वस्य हेतौ आरोपाद् उपाधिरिति व्यवहारः तद्वत् साधनव्यापकत्वस्य उपाधौ विद्यमानत्वात् साध्ये हेतुव्यापकत्वम् उपाधौ विद्यते प्रकृते तद् साध्ये आरोप्यते इति एतावन्मात्रं तत्र अस्ति पक्षान्तरम् लक्षणं न उपाधिप्रयुक्तं तत् इति अस्ति प्रयुक्तत्वं नाम अत्र व्यापकत्वम् इति एकः पक्षः लिखितः तैः अन्यत् अस्तु वदन्तु तथा च यथा वर्षादिवत् इत्यनेन दृष्टान्तः तत्र वर्षादिनत्वात् वर्षादिनं वर्षादिनपूर्वकं यथा न भवति विशेषतः प्रयोजकान्तरवशादेव वर्षादिनं वर्षादिनत्वव्यवहारः उपपद्यते तथैव अत्रापि अहोरात्रपूर्वकं न भवति अन्यदेव तत्र भवति किम् इत्युक्तौ भवः ब्रह्माण्डसंस्थितिः स एव अत्र उपाधिः भवति इति तत्र तथा च प्रलयः नैव भवति प्रलयः नैव भवति इत्यत्र यत् भवद्भिः अनुमानं प्रयुक्तं तद् अनुमानं सोपाधिकम् इति सिद्धम् ब्रह्माण्डस्थितिकाले अहोरात्रपूर्वकत्वं भवति ब्रह्माण्डस्थितिकाले एवं खलु अर्थः अहोरात्रम् अहोरात्रपूर्वकं न भवति अहोरात्रत्वादिदनुमानं तत्र भवः उपाधिः ब्रह्माण्डस्थितिः उपाधिः तर्हि कोऽर्थः ब्रह्माण्डस्थितौ व्याप्यत्वमस्ति तत्र अहोरात्रत्वे आरोप्यते इति खलु अर्थः ब्रह्माण्डस्थितिकाले एव अयं नियमः वर्तते ततः पूर्वं तु न भवति तथा च वर्षादिवत् भवोपाधिः इत्यनेन प्रलयबाधकम् अनुमानं यदस्ति तद्दूषितम् इदानीं द्वितीयं प्रलयबाधकम् अनुमानं अंगीकरोति ब्रह्माण्डस्थितिं सर्वे ब्रह्माण्डस्थितिम् अंगीकरोति सः ब्रह्माण्ड प्रलय निराकर्ता ब्रह्माण्डस्य स्थितिमेव अंगीकरोति प्रलयकालत्वेन अनुगतः यः कालः तत्र ब्रह्माण्डस्थितिमेव अंगीकरोति सः तस्मात् इति अनुमानेन किं साधितं स्यात् प्रलय भवतां प्रश्नः प्रलयकाले ब्रह्माण्डस्थितिः न भवति इति वा प्रलयकालत्वेन अनुगतः कश्चन कालः इति गृह्णीमः तस्मिन् काले ब्रह्माण्डादिकं विद्यते वा न वा इति विचारः ग्रन्थे तावत् सृष्टि
अनुवृत्ति निमित्तभूतः ब्रह्मांड संस्थिति पदार्थः इति उक्तं। नाम सर्ग अनुवृत्ति निमित्तः इति उक्तं, निमित्तभूतः इति। तत्र तथाविध ब्रह्मांड संस्थिति पदार्थस्तु तेन परेणापि अङ्गीकर्तव्यं। नाङ्गीकृतः सः अङ्गीक्रियते न एव सर्वदा भवति। तेषां प्रतिपक्षिणां मते संसार अनुवृत्तिकाले एव सर्वं सर्ग इत्यपि न संसार अनुवृत्तिकाले सर्ग इति न अत्र द्वितीयम् अनुमानमस्ति पुण्यपापात्मककर्माणि न युगपत् निरुद्धस्वकार्याणि विषमविपाककालकत्वात् इति अनुमानं। नाम अस्य अनुमानस्य कः अर्थः इत्युक्तौ पुण्यपापात्मककर्माणि एकदा तावत् किं फलसम्पादकानि न भवन्ति। भवद्भिः प्रलयः इति कश्चन पदार्थः अङ्गीक्रियते चेत् युगपत् फलस्य निरोधः नाम कोऽर्थः क्रमेणैव भवति अनुवर्तते इत्यर्थः। भवद्भिः प्रलयः इति कश्चन पदार्थः अङ्गीक्रियते चेत् सर्वेषां पुण्यपापात्मककर्मणां किं फलसम्पादकत्वम् युगपदेव फलसम्पादकत्वम् अङ्गीकर्तव्यं स्यात्। तदेव एवं भाषया उक्तं युगपद् निरुद्धस्वकार्याणि न भवन्ति। तथा च प्रलयः इति कश्चन पदार्थः अङ्गीक्रियते चेत् भवद्भिः सर्वेषामपि कर्मणां पुण्यपापात्मककर्मणां फलसम्पादकत्वम् एकदा एव अङ्गीकर्तव्यं स्यात्। एकस्मिन्नेव समये निरोधः न भवति सर्वेषां क्रमेण इत्येव सः पूर्वपक्षी क्रमेणैव भवति इति कृत्वा प्रलयः इति कश्चन पदार्थः नैव भवति। अन्तिमं यत् कर्म तस्य फलं यदा अनुभूतं तदनन्तरं तु किमपि न उत्पद्यते प्रलयः अङ्गीकर्तुं एकस्य उच्यते वा सर्वेषाम् उच्यते वा इत्यपि अवान्तरप्रश्नः वर्तते। वृत्तिरोधः सुषुप्तौ भोगजनकव्यापारनिरोधः यथा वर्तते तथैव प्रलयकालेपि सर्वेषां पुण्यपापात्मककर्मणां तावत् फलनिरोधः उपपद्यते। फलनिरोधः वृत्तिरोधः इति किल अस्ति। एवं वृत्तिरोधः उपपद्यते। वृत्तिर्नाम फलविशेषः अत्र मया गृहीतः। वृत्तिना व्यापारनिरोधः कार्यकरत्वं विपाकः न भवति इति सुषुप्तिवत् इत्यनेन अनुमानेन उक्तं। तदपि अनुमानं दूषितं। तृतीयं दूषणं तैः उच्यते प्रलयः इति कश्चन पदार्थः अङ्गीक्रियते चेत् तृतीयम् ब्राह्मणाः ब्राह्मणजन्याः ब्राह्मणत्वात् इति अनुमानं यदस्ति तदेव अनुमानं प्रलयबाधकमस्ति। भवद्भिः प्रलयः इति किञ्चित् पदार्थः अङ्गीक्रियते चेत् सर्ग आरम्भे यः ब्राह्मणविशेषः वर्तते तस्य ब्राह्मणविशेषे ब्राह्मणजन्यत्वं कथं सम्पाद्यते। अतः प्रकृते ब्राह्मणः ब्राह्मणजन्यः ब्राह्मणत्वात् इत्यनुमानेन अत्र प्रलयः बाधितः भवति इत्यनुमानेन इति तैः प्रतिपादितं। मुखतो ह्यसृज्यन्त सर्वत्र अस्ति। पूज्यत्वात् ब्राह्मणपर्यन्तं कथं वदति। अत्र पूर्वपक्षी यः वर्तते मीमांसकः ब्राह्मण्यं किञ्चित् पूजयति इति कृत्वा तत्र ब्राह्मणादिव्यवस्था नोपपद्येत। सः पूजयति ब्राह्मण्यं सः पूजयति वा मीमांसकः ब्राह्मणान् पूजयति समीचीनं। तत्र कर्मणि बहु श्रद्धा वर्तते इति कृत्वा स एव मीमांसकः अर्थवादाधिकरणे किम् उक्तवान् किं वद न चैतद् विद्मः ब्राह्मणा वा
न ब्राह्मणा वा इति उक्तवान् तत्र विशुद्धमातापितृजन्यत्वम् इत्यादि बहूनि लक्षणानि खण्डितानि तत्र स्त्यपराधात् कर्तुश्च पुत्रदर्शनम् इति सूत्रम् तत्र तृतीयम् एतद् अनुमाने दूषणमस्ति उद्भिद्वृश्चिकवत् वर्णाः इति तृतीयपादः नाम वर्णाः नाम ब्राह्मणवर्णाः ब्राह्मणजन्याः एव भवेयुः इति न सर्गारम्भे विजातीयेभ्यः अपि ब्राह्मणाः भवितुमर्हन्ति तत्र दृष्टान्तः वर्तते विश्वामित्रवत् इति उच्यते गोमयात् गोमयात् यथा वृश्चिकोत्पत्तिः वृश्चिकः वृश्चिकपूर्वकः इति तु नास्त्येव गोमयादपि वृश्चिकोत्पत्तिः दृश्यते तथैव अत्रापि सर्गारम्भे तावत् यः प्राथमिकः ब्राह्मणः सः ब्राह्मणजन्यः एव भवेत् वर्षासु गोमयात् वृश्चिक इति हेमन्तेऽपि किं न स्यात् परन्तु तत्र वृश्चिकीजन्यवृश्चिकस्य एवं गोमयजन्यवृश्चिकस्य च वैजात्यमस्ति तस्मात् वैजात्यं नाम वृश्चिकत्वं तु साधारणं वृश्चिकत्वं तु उभयत्र वर्तते तारणवह्नि अरणिजन्यवह्नि नाम यथा वैजात्यं तथा अयं विचारः वेदान्तेऽपि नविलक्षणत्वाधिकरणे आगच्छति किल नविलक्षणत्वाधिकरणे अयं विचारः आगच्छति अतः उदयनाचार्यैः उक्तं गोमयात् शालूकः इति गोमयात् शालूकः शालूकः इति हेमन्तेऽपि अंगीक्रियतां भो तत्र नास्ति वृश्चिका इति उपदेशः यदा अस्ति तदा कथञ्चित् वृश्चिकत्वजातिः एका स्यात् नाम अग्नित्ववत् भवतः समयः जातः एवम् अङ्गीक्रियते चेत् अयं ब्राह्मणजन्यः ब्राह्मणत्वादित्यत्र हेतुः यः अस्ति सः व्यभिचारी स्यात् कुतः ब्राह्मणजन्यत्वाभावति सर्गारम्भे यः ब्राह्मणः आसीत् तस्मिन् ब्राह्मणत्वं तु वर्तते इति कृत्वा व्यभिचारी स्यात् खलु इति चेत् तत्र योनिजत्वे सति इति विशेषणं प्रक्षिप्य तस्य व्यभिचारित्वं वारितं भवति तर्हि इदानीमपि जायतां तथा ब्राह्मणः यः वर्तते इदानीं सः किञ्चित् ब्राह्मणजन्यः मा भूत् विजातीयादेव सः ब्राह्मणः भवतु इति चेत् तदा एतैः उक्तरीत्या वर्षाकाले तावत् गोमयात् वृश्चिकः भवति अथवा शालूकः भेकः भवति हेमन्ते तु न भवति हेमन्तेऽपि भवतु इति प्रश्नस्तु भवता न क्रियते तद्वत् इदानीमपि तत्र ब्राह्मणजन्यः मा भूत् अन्य विजातीयादेव ब्राह्मणः भवतु इति तु न प्रष्टव्यम् इति आचार्यैः एव प्रतिपादितम् अनन्तरं प्रलयबाधकं मायावत् समयादयः प्रलयबाधकं चतुर्थम् अनुमानं तत्र उक्तं चतुर्थं बाधकं वर्गः इति अङ्गीक्रियते तर्हि सङ्केतग्राहकं प्रमाणं तु न भवति व्यवहारः न भवति तर्हि व्यवहारादिकं नास्ति चेत् कथं शक्तिग्राहः भवति कथं वा शाब्दव्यवहारः कथं भवति घटपटादि निर्माणं कथं भवति तदपि घटनिष्पादनक्रिया या वर्तते किञ्चित् क्रियान्तरपूर्विका भवति घटनिष्पादनक्रियात्वात् सर्गारम्भे कुलालादिः न भवति इति कृत्वा तत्र घटनिर्माणसम्प्रदायः यः वर्तते तत् कथम् उपपद्यते इति अत्र प्रश्नः समाधानमुच्यते मायावत् समयादयः मायावी नाम तत्र तमिळ्भाषायाम् उच्यते तद् विल्लु इदं
स्थित किं तत् पात्रं संस्थाप्य ततः दारु यद् वर्तते प्रतिमादिकं तत् स्वीकृत्य अन्यः कश्चन ततः एवम् आदिशति दारुपुत्रक तम् आनय इति गत्वा आनयति तत् पार्श्वस्थः बालः तद् दृष्ट्वा चेतनं व्यवहारादिव तत् किं शक्तिग्रहः तेन सम्पाद्यते पार्श्वस्थेन बालेन तद्वदेव सर्गारम्भे ईश्वरेण किञ्चित् तथाविध व्यवहारः पाठ्यते तदा एव प्राथमिकः पुरुषः यत् सर्वं सङ्केतादिकं गृह्णाति ततः परं व्यवहारः अनुवर्तते इति मायावत् समयादयः इति चतुर्थपादेन अयं यः दोषः प्रलयः न भवति इति यत् प्रतिपादितं तद् प्रलयस्तु भवत्येव इति एवं रीत्या दूषणानि तत्र दत्वा प्रलयादिकं सम्भवति इति कृत्वा प्रवाह अविच्छेदरूपं नित्यत्वमपि वेदानां न भवति इति साधितं। प्रलयकाले एते सर्वे कुत्र आसन् इति कश्चन प्रश्नः कृतः किल तद् कुपितकपोलान्तर्गत कुपित मशकवत् दवदहन दह्यमान दारूदन विघूर्ण किमपि एतादृश किं भवति गद्यमस्ति अत्र दवदहन दन्दह्यमान दारूदरे किम् अस्ति कश्चन मशकः वर्तते कृमिविशेषः सोऽपि नश्यति कुपितकपि कपोलान्तर्गत वस्तुनि धान्यं वा किञ्चित् तत्र किञ्चित् कृमिविशेषः वर्तते औदुम्बरफलं तत्र एकः विषयः वासुदेवाचार्येण पृष्टः एतेन पृष्टः तत्र ब्रह्माण्डस्थितिः इत्युच्यते किल ब्रह्माण्डम् अनुवर्तमानम् एव स्वीक्रियते इति यतैरुक्तं परन्तु परमते ब्रह्माण्डं तु नित्यमेव किल नित्यं सर्वदा वर्तते नित्यं वा न वा सर्वदा वर्तते इति चेत् तत्र समाधानं तस्य सावयवत्वेन हेतुना तस्य अनित्यत्वं सम्पादनीयं नैयायिकमते व्याख्याने वर्तते नहीं तथा नास्ति अन्येषां मते ब्रह्माण्डस्य तु नित्यत्वमेव स्वीक्रियते न कदाचित् अनीदृशं जगति इत्यस्य कोऽर्थः वयं सर्वे गच्छामः आगच्छामः प्राणिनः मया अनीदृशं अनीदम् इत्युक्तं वेगेन उक्तं इदं नासीत् परन्तु ब्रह्माण्डविषये आचार्यशास्त्रिणः ब्रह्माण्डविषये किं भवति ब्रह्माण्डं तथैव अस्ति तत्र विद्यमानप्राणिनः पदार्थाः तत्र गच्छन्ति आगच्छन्ति एवमेव स्वीकर्तव्यं किल भूमिरेव नास्ति इति वक्तुं शक्यते इयं भूमिः तथैव पूर्वमपि आसीत् इतस्ततः जलमत्र अन्तः गतम् अस्तु तत्र नवीनमहाभागः नवीनतरभाषया सम्यक् उक्तवान् यदुपलभ्यते तदस्ति यन्नोपलभ्यते तन्नास्ति ईश्वरादयः नोपलभ्यन्ते अतः न सन्ति इति। तर्हि